अथ ध्यान मातर्मे मधुगैड महिष प्राणापहारोद्य मे हे धूम्रलोचन वधे हे चंडमुंडारिनी निशेषीक्तबीजदनुजे निशुंभावे शुंभध्वंसिनी संहाराशु दुर्गे नमस्ते अंबि के अष्ट भुज महिष्मा मर्नी सशंखचक्रां शरशूलधारिणी तिव्योगी सहजात दुर्गा सदा शरणमहम प्रवदे महिषमस्तगनर्तविनोदनस्फुडरणन्मणिनूपुरमेघला जननरक्षणमोक्षविधायिनी जयदु शुम्भनिशुम्भनिषूदिनी ब्रह्माणि कमलेन्दुसौम्यवदना माहेश्वरी लीलया कौमारी रिपुदर्पनाशनकरी चक्रायुधा वैष्णवी वाराही घनघोरघर्घरमुघी दंश्री च वज्रायुधा चामुण्डा गणनाधरुद्रसहिता रक्षन्तु मां मातरः उद्धतौ मधुकैडभौ महिषासुरं च निहत्य तं धूम्रलोचनचण्डमुण्डकरक्तबीजमुकांश तान् दुष्टशुम्भनिशुम्भमर्दिनि नन्दितामरवन्दिते विष्टपत्रयतुष्टिकारिणि भद्रकाली नमोऽस्तु ते लक्ष्मीप्रदानसमये नवविद्रुमाभाम् विद्याप्रदानसमये शरदिन्दुशुभ्रां विद्वेषिवर्गविजये पितमालनीलां देवीं त्रिलोकजननीं शरणं प्रवद्ये चन्द्रहासं त्रिशूलं च शङ्खचक्रगदांस्तधा धनुर्बाणं च मुसलं पिङ्गळं मुष्टिमेव च पाशाङ्गुशभुसुण्डीश्च मुद्गरं परशुं तधा वज्रायुधं च कुन्दं च खड्वाङ्गं च हलायुधं तूणीरं क्षुरिकां मुद्रां तोमरं पानपात्रकम् पट्टसं दण्डनागं च कुन्ददन्तौ तथैव च दर्पणं रुद्रवीणां च बिभ्रद्वात्रिंशदुस्थलां पद्मरागप्रभां देवीं बालार्ककिरणारुणां रक्तवस्त्रपरिधानाम् रक्तमाल्यानुलेपनां दशपादाम्बुजां देवीं दशमण्डलपूरितां दशाननां त्रिनेत्रां च समुन्नतपयोधराम् एवं ध्यायेन्महाज्वालां महिषासुरमर्दिनी सर्वदारिद्र्यशमनीं सर्वदुःखनिवारिणीं ब्रह्माण्डमध्यजिह्वां तां महावक्त्रकराणिं दशसाहस्रदोर्दण्डां नानाशस्त्रास्त्रधारिणीं विचित्रायुधसन्नद्धां विश्वरूपां शिवात्मिका दानवान्तकरीं देवीं रक्तबीजवधोद्यथां रक्तवस्त्रधरां चण्डीं भीषणामदिभैरवां सम्पूर्णयौवनां लक्ष्मीं कालिकां कमलाननाम् मधुकैडभसंहारिं महिषासुरमर्दिनीं चण्डमुण्डशिरश्चैत्रीं सर्वदैत्यनिषूदिनीं रक्तबीजस्य संहर्त्रीं अशेषा सुरभक्षिणीं निशुम्भशुम्भमधनीं अशेषायुधभीषणाम् महाब्रह्माण्डमालाङ्गीं सर्वाभरणभूषितां वेतालवाहनारूढां सिंहव्याघ्रादिवाहनां नररक्तप्रियां मायां मधुमां सोपहारिणी तामष्टादशपीठस्तां त्रिपुरामधिदेवतां वन्दे विश्वेश्वरीं देवीं भुक्तिमुक्तिफलप्रदाम् इदं सप्तशदी ध्यानं सर्वरक्षाकरं नृणां रसं रसायनं सिद्ध्येत् गुलिकाञ्जनसिद्धितं पादुगायुगलं सिद्ध्येत् मन्त्रसिद्धिकरं नृणां सौन्दर्यराजसम्मानपुत्रपौत्राभिवर्धनम् ऐश्वर्यलाभविजयभुक्तिमुक्तिफलप्रदं सदा सन्निहितां लक्ष्मीं चण्डिगां मम देवतां स्मरे प्रयत्नेन षण्मासात्

मत्तमादङ्गगामिनी धवलीकृतदिक्चक्रे हंसपुङ्गववाहने करुणां कुरु माहेशी महेशकृतवैभवे मयूरपुङ्गवारूढवाहने वरदायिनी वैष्णवीत्वं वरारोहे फल प्रदे विहंगमकुलाधीश वरवाहन वैभव ये हिरा मे भूते चक्षुषोरिह मृगाशकलोत्से मृगाधीवाहने ऐ्रींद्राणी चे भोग दृढ़ी कृदयाधे वरवारणवाहने निजमङ्गं ममरिपो जहित्वं मुण्ढमालय दर्शयत्वं च चामुण्डे चण्डीविक्रमविश्रुते प्रतप्त हेमालङ्कार प्रभापूरि प्राप्तयेवो एव विभूतीनां प्रसन्नाः सन्तु मातरः यैदं शृणुया नित्यं त्रिसन्ध्यां यः पठे नरः रणकोट्यापहरणं रोगदारिद्र्यनाशनं सर्वसिद्धिकरं पुण्यं सर्वकामफलप्रदम् भक्तानन्दकरीं देवीं परब्रह्मस्वरूपिणी इति ध्यानम् ॐ नमः ॐ श्रीमहादेवी नमः